मदन। मदन। रिकॉर्डिंग, एक एक मिनट, रिकॉर्डिंग शुरू। We are learning Mukundamala Stotram and today we will be learning from 22nd Sutra onwards. Repeat after me. Madana Madana Madan Parihara Parihara Parihar Sthitim Sthitim स्थितिं Madiye Madiye Manasi Manasi मनसि Mukunda Mukunda Pada Aravinda Pada Arvind Aravinda Dhamni Dhamni Hara Hara Nayana Nayana Krishanuna कृष्णानुना Krishaha Krushaha कृशः Asi Asi असि Smarasi Smarasi असि Na Chakra Na Chakra Parakramam Parakramam Murarehe Murare Madana Parihara Sthitim Madiye Madan Madana Parihar Parihara Sthitim Madiye Manasi Mukunda Padaravinda Dhamni Manasi Mukund पदारविन्द धाम्नि Haranayana Krishanuna Krishosi Haranayana Haranayan Krishanuna कृशानुना कृशानुना कृशोऽसि Smarasina Chakra Parakramam Murarehe स्मरसि न स्मरसि न चक्र चक्र पराक्रमं मुरारेः Parakramam Murarehe Madana Parihara Sthitim Madiye Manasi Mukunda Padaravinda Dhamni Madan Parihar स्थितिं Madan Parihar मदीये स्थितिं मदीये मनसि मुकुन्द मनसि मुकुन्द पदारविन्द धाम्नि Haranayana Krishanuna Krishosi Smarasi na Chakra Parakramam Murarehe Haranayan Haranayana कृशानुना Krishanuna कृशोऽसि Krishosi स्मरसि न चक्र पराक्रमं मुरारेः Murarehe Pura shlok. Madana Parihara Sthitim Madiye Manasi Mukunda Padaravinda Dhamni Haranayana Krishanuna Krishosi Smarasi na Chakra Parakramam Murarehe Madana Parihara Sthitim Madiye Manasi Mukunda Padaravinda Dhamni Haranayana Krishanuna Krishosi स्मरसि न चक्र पराक्रमं मुरारेः। O Cupid, abandon your residence in my mind, which is now the home of Lord Mukunda's lotus feet. You have already been incinerated by Lord Shiva's fiery glance. So, why have you forgotten the power of Lord Murari's disc? Madana Parihara Sthitim Madiye Madan Parihar स्थितिं मदीये Madana Parihara Sthitim Madiye Madana Madan Parihar स्थितिं मदीये Manasi Mukunda Padaravinda Dhamni Manasi मनसि मुकुन्द पदारविन्द Manasi Mukunda Padaravinda Dhamni मनसि मनसि मुकुन्द पदारविन्द धाम्नि Haranayana Krishanuna Krishosi Haranayana Haranayan Krishanuna Krishosi. हरनयन कृशासुना कृशोऽसि। हरनयन कृशानुनासि। स्मरसि न चक्रपराक्रमं मुरारेः। स्मरसि न चक्रपराक्रमं मुरारे। स्मरसि न चक्रपराक्रमं मुरारेः। स्मरसि न चक्रपराक्रमं मुरारे। मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि। मदन मदन परिहर मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि। मदन परिहर स्थितिं मनसि मुकुन्द पदारविन्द धाम्नि। हरिनयन कृशासुना कृशोऽसि। स्मरसि न चक्रपराक्रमं मुरारेः। हरनयन कृशानुना कृशोषि। स्मरसि न चक्रपराक्रमं मुरारे। हरनयन कृशासुना कृशोऽसि। स्मरसि न चक्रपराक्रमं मुरारेः। हरनयन कृशानुना कृशोषि। स्मरसि न चक्रपराक्रमं मुरारे। पूरा श्लोक। मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि। हरनयन कृशासुना कृशोऽसि। स्मरसि न चक्रपराक्रमं मुरारेः। मदन मदन परिहर स्थितिं मनसि मनसि मुकुन्द पदारविन्द धाम्नि। हरनयन कृशानुना कृशोषि। स्मरसि न चक्रपराक्रमे मुरारे। मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि। हरनयन कृशासुना कृशोऽसि। स्मरसि न चक्रपराक्रमं मुरारेः। मदन मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द हरनयन कृशानुना कृशोषि। स्मरसि न चक्रपराक्रमं मुरारे। Verse number 23. नाथे नाथे धातरी धातरी भोगी भोगी भोग भोग शयने शयने नारायणे माधवे नारायणे माधवे देवे देवे देवकी नंदने देवकी नंदने सुरवरे सुरवरे चक्र आयुधे चक्र आयुधे शार्ङ्गिणी शार्ङ्गिणी लीला लीला अशेष अशेष जगत जगत प्रपंच प्रपंच जठरे जठरे। विश्व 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 ईश्वरे ईश्वरे श्रीधरे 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 गोविन्दे गोविन्दे कुरु कुरु चित्तवृत्तिं चित्तवृत्तिम् अचलाम् अचलाम् अन्यैः अन्यैः तु किं किं वर्तनैः वर्तनैः नाथे दातरि भोगि भोग शयने नारायणे माधवे। नाथे धातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी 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 लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु किं वर्तनैः। गोविन्दे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु किं वर्तनैः। दो लाइन। नाथे धातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। नाथे धातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु किं वर्तनैः। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे गोविन्दे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु वर्तनैः। पुरश्लोक। नाथे दातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु किं वर्तनैः। नाथे धातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविन्दे कुरु चित्तवृत्तिम् अचलम् अन्यैस्तु किं वर्तनैः। ट्रांसलेशन देखेंगे। Think only of your master and sustainer, the Supreme Lord, who is known as Narayana and Madhava, and who lies on the body of the serpent Ananta. He is the darling son of Devaki, the hero of the demigods, and the lord of the cows. And he holds a conch shell and the bow Sharanga. He is the husband of the goddess of fortune and the controller of all the universes, which he manifests from his abdomen as a pastime. What will you gain by thinking of anything else? अभी हम हर एक लाइन ट्यून में सीखेंगे। नाते धातरि भोगी भोग शयने नारायणे माधवे। धातरि भोगि भोग शयने माधवे। नाथे धातरि भोगी भोग शयने नारायणे माधवे। नाथे धातरि भोगि भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। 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 लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। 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 गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु वर्तनैः। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। दो दो लाइन। नाथे दातरि भोगी भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। धातरि भोगी भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। नाथे धातरि भोगी भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। नाथे धातरि भोगी भोग शयने नारायणे माधवे। देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिनी। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे। गोविंदे कुरु चित्त वृत्तिमचलम् अन्यैस्तु किं वर्तनैः। लीलाशेष जगत्प्रपञ्च जठरे विश्वेश्वरे श्रीधरे गोविन्दे कुरुचित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। पूरा श्लोक। नाथे दातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नन्दने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत् प्रपञ्च जठरे विश्वेश्वरे श्रीधरे गोविन्दे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। नाथे दातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नन्दने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत्प्रपञ्चजठरे विश्वेश्वरे श्रीधरे गोविन्दे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। वर्तनैः। One more time. नाथे दातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नन्दने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत् प्रपञ्च जठरे विश्वेश्वरे श्रीधरे गोविन्दे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। नाथे दातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नन्दने चक्रायुधे शार्ङ्गिणी लीलाशेष जगत्प्रपञ्च जठरे विश्वेश्वरे श्रीधरे श्रीधरे गोविन्दे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। Sutra number 24. Ma draksham. Ma draksham. Ma draksham. Ma draksham. Ksheena. Ksheena. Punyan. Punyan. Kshanam. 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 Api. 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 Bhavatah. Bhavatah. Bhakti. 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 Hinan. Hinan. Padabje. Padabje. Ma shrausham. Ma shrausham. Shravya. Shravya. Bandham. Bandham. Tava charitam. Tava charitam. Apasya. Apasya. Anyat. Anyat. Akhyana. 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 Jatam. Jatam. Ma smarsham. Ma smarsham. Smarsham. Madhava. Madhava. Tvam api. Tvam api. Bhuvanapate. Bhuvanapate. Chetasa. Chetasa. Apahanuvanan. Apahanuvanan. Ma bhuvam. Ma bhuvam. Ma bhuvam. Ma bhuvam. Tvat saparya. Tvat saparya. Vyatikara. Vyatikara. Rahitaha. रहिताः जन्म जन्म अन्तरे जन्म जन्म अन्तरे अपि अपि मा द्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे। मा द्राक्षं क्षीणपुण्यानशिक्षणम् अपि भवतो भक्तिहीनान् पदाब्जे। और एक बार, मा द्राक्षं क्षीण पुण्यान् क्षणम् अपि भवतो भक्तिहीनान् पदाब्जे। मा द्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे। मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यानद् आख्यानजातम्। मा शौचं शब्दबन्धं तव चरितम् अपास्यानजातम्। और एक बार, मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान्यद् आख्यानजातम्। मा शौचं श्राव्यबन्धं तव चरितम् अपास्यानजातम्। आख्यातं जातम्। मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पहनुवानान्। मा भुवनपते हनुमानन्। और एक बार, मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पहनुवानान्। मा स्मार्षं माधव भुवनपते चेतसा अपहनुमानान्। मा भुवं त्वत् सपर्त्या व्यतिकर रहितो जन्म जन्मान्तरेऽपि। मा भुवं त्वत्सपर्या व्यतिकर रहितो जन्म जन्मान्तरेऽपि। एक बार, मा भुवं त्वत्सपर्या व्यतिकर रहितो जन्म जन्मान्तरेऽपि। मा पर्या व्यतिकर जन्मान्तरेऽपि। दो लाइन। मा द्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे। मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान् यद् आख्यानजातम्। मा द्राक्षं क्षीणपुण्यान् क्षणमपि भक्तिहीनान् पदाब्जे। शब्दबन्धं तव चरितम् अपास्यानजातम्। आख्यानजातम्। त्वम् अपि भुवपते। Third and fourth line. मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान्। मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। मा जन्म जन्मान्तरेऽपि। पूरा श्लोक ध्यान से सुनकर धीरे से अच्छी तरह से बोलना। माद्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्य बन्धं तव चरितम् अपास्यान्यत् आख्यान जातम् मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान् मा भुवं सपर्या व्यतिकर रहितो जन्म जन्मान्तरेऽपि। क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा शोषं बन्धं तव चरितं अपश्यान्यत् जातं मा माधव त्वामपि भुवनपते चेतसा अनुभावान् मा भुवं सपर्या व्यतिकर जन्म जन्मान्तरेऽपि। Translation देखेंगे। O Madhava, please do not let me even glance at those whose pious credits are so depleted that they have no devotion for your lotus feet. Please do not let me be distracted from listening to the worthy narrations of your pastimes and become interested in other topics. Please, O Lord of the universe, let me pay no attention to those who avoid thinking of you, and let me never be unable to serve you in some menial way, birth after birth. Beautiful shloka. माद्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे क्षणमपि भवतो पदाब्जे माद्राक्षं क्षीण पुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्य बन्धं तव चरितम् अपास्यान्यत् आख्यान जातम् श्राव्यबन्धं तव चरितम् मा श्रौषं श्राव्य बन्धं तव चरितम् अपास्यान्यदाख्यान जातम् श्राव्यबन्धं तव चरितम् अपस्यान्यदाख्यानजातम् मा स्मार्षं माधव त्वामपि भुवनपते चेतसा पनुवानान् मा माधवत्वामपि भुवनपते चेतसा मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान् माधवत्वामपि भुवनपते चेतसा मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। जन्म जन्मान्तरेऽपि मा भुवं त्वत्सपर्या व्यतिकररहितो। जन्म जन्मान्तरेऽपि दो लाइन। माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान् यदाख्यान जातम्। माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान्यदाख्यान जातम्। मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान् मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। मा स्मार्षं माधव त्वामपि भुवनपते चेतसा पनुवानान् मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। पूरा श्लोक। माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान् यद् आख्यान जातम्। मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान् मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। One more time. माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव चरितम् अपास्यान्यदाख्यान जातम्। मा स्मार्षं माधव त्वाम् अपि भुवनपते चेतसा पनुवानान्। मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। माद्राक्षं भवतु भक्तिहीनपदं आज सीखा हुआ श्लोक एक बार पारायण होगा। 22, 23, 24, वर्स नंबर 22। मदन परिहर स्थितिं मदीये मनसि मुकुन्द पदारविन्द धाम्नि हरनयन कृशासुना कृशोऽसि स्मरसि न चक्र पराक्रमं मुरारेः। वर्स नंबर 23। नाते धातरि भोगि भोगशयने नारायणे माधवे देवे देवकी नंदने सुरवरे चक्रायुधे शार्ङ्गिणी लीलाशेष जगत् प्रपंच जठरे विश्वेश्वरे श्रीधरे गोविंदे कुरु चित्तवृत्तिमचलम् अन्यैस्तु किं वर्तनैः। वर्स नंबर 24। माद्राक्षं क्षीणपुण्यान् क्षणमपि भवतो भक्तिहीनान् पदाब्जे मा श्रौषं श्राव्यबन्धं तव मा श्रोषं श्राव्यबन्धं तव चरितम् अपास्यान्यदाख्यानजातम् मा स्पार्शं माधवत्वाम् अपि भुवनपते चेतसा पनुवाना मा भुवं त्वत्सपर्या व्यतिकररहितो जन्म जन्मान्तरेऽपि। Repeat after me. Hare Krishna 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Rama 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 Hare Hare.